नमस्कारः, स्वागतमत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ताप्रसारणे। अहमस्मि ऋषिराज पाठकः। सम्प्रति अद्यतनवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी देशत्रयस्य यात्रायाः द्वितीयचरणार्थं मंगोलिया देशं सम्प्राप्तः। तत्र राजधान्याम् उलान् बटोर नगरे प्रधानमन्त्रिणा औपचारिकं स्वागतं सम्पन्नम्। अवसरेऽस्मिन् मंगोलिया देशस्य प्रधानमन्त्री चिमेत सैखान बिलेगः अपि उपस्थित आसीत्, यं प्रधानमन्त्री श्री मोदी मिलितवान्। भारत मंगोलिया देशयोर्मध्ये परमाणु ऊर्जा, सूचना प्रौद्योगिकी, साइबर इति अन्तर्जालकीय सुरक्षा विषयकं सम्भाषणं मुख्य विषयत्वेन स्थास्यति इति सम्भाव्यते। प्रधानमन्त्री गन्दरमठं गतवान्, बोधिवृक्षस्य च एकं पादपं च समर्पितवान्। असौ मठस्य हम्बालामाम् अपि मिलितवान्। प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः चीन यात्रायाम् आर्थिक सम्बन्धान् समुन्नयद्भिः द्वयोः देशयोः समवायैः शंघाई नगरे व्यापारवाद सभोपवेशने $22 मितानां 26 व्यापारिक सन्धिषु हस्ताक्षरितम्। उपवेशनेऽस्मिन् देशद्वयस्य 200 उद्योगपतिभिः भागग्रहणं कृतम्। इतः प्राक् प्रधानमन्त्रिणा चीन हांगकांग देशयोः 22 संख्याकानां बृहत् समवायानां प्रमुख कार्यकार्यधिकारिभिः साकमपि उपवेशनं कृतम्। मेक इन इंडिया इति परियोजनायाः च कृते ते आमन्त्रिताः। प्रधानमन्त्रिणा गतदिने शंघाई नगरे फोदान विश्वविद्यालये गांधी भारतीयाध्ययन केन्द्रं समुद्घाटितम्। केन्द्रमेतत् चीनदेशीय छात्रेभ्यः भारतीय संस्कृति दर्शनयोः महात्मा गान्धिनश्च विषये व्यापकं ज्ञानं सुलभायिष्यति। सममेव च भारतीय समुदायेन आयोजितं स्वागतं सम्बोधयन् असौ न्यगादीत् यत् भारतं चीनं च मिलित्वा जगते काञ्चित् नूतनां दिशं सुनिश्चेतुं प्रभवतः। प्रशासनं देशे उद्योग व्यवसायं सरलीकर्तुम् अथ च समवायविधौ परिवर्तन विषये च परामर्शान् दातुं काञ्चित् विशिष्टां समितिं विरचयिष्यति। समवाया अधिनियमे पूर्वमपि प्रशासनेन संशोधनं कृतमासीत्। वित्तमन्त्री श्री अरुण जेटली न्यगादीत् यत् समितिरियम् अग्रिमं सप्ताहं यावत् विरचयिष्यते। तेन उदीरितं यत् प्रशासनं समितितः प्राप्तान् परामर्शान् आधारीकृत्य विधौ इतोपि संशोधनं कर्तुं शक्नोति। समितिः नियमान् सरलतरान् विधातुं सर्वैः सम्बद्धपक्षैः सह वार्तां विधास्यति। वित्तमन्त्रिणा एतदपि प्रोक्तं यन्नूतनायकर प्रतिनिवर्तनपत्रम् इतोपि सरलतररूपे विरचयिष्यते। विदेशमन्त्री सुषमा स्वराजः अस्मिन् वर्षे सितंबर मासे 10 दिनाङ्कात् प्रभृति 12 दिनाङ्कं यावत् भोपाल प्रदेशे समायोज्यमानस्य 10 विश्व हिंदी सम्मेलनस्य वेबसाइट इत्यन्तर्जालीय संकेतं शुभंकरं च लोकेभ्यः अर्पितवती। 10 हिंदी सम्मेलनार्थं www.vishwahindisammelan.gov.in इति अन्तर्जालीयः संकेतो विनिर्मितः। अन्तर्जालीय संकेतस्य अनावरणानन्तरम् एतत् सम्मेलनार्थम् अस्मिन् संकेते पञ्जीकरणं कर्तुं शक्यम्। पञ्जीकरणार्थं सामान्यजनेभ्यः 500 रूप्यकात्मकं, छात्रेभ्यश्च 1,000 रूप्यकात्मकं शुल्कं सुनिश्चितम्। अवसरेऽस्मिन् सुषमा स्वराजः न्यगादीत् यत् सम्मेलनेऽस्मिन् विश्वे हिन्द्याः प्रचार विषये गंभीरतया विचारो विधास्यते। सम्मेलनार्थं हिंदी जगत विस्तार और संभावनाएं इत्ययं विषयो मुख्य विषयत्वेन चितः। स्मार्ट सिटी परियोजना प्रधानमन्त्रिणः महत्वाकांक्षिणी परियोजना वर्तते। प्रस्तूयते तद्विषये एकं विवरणम्। भारतस्य अभिज्ञानम् अधुनावधिप्रायेण सर्पाणाम् आहितुण्डिकानां च रेणुरूषित जनसङ्कुल राष्ट्रत्वेन अवर्तत, परन्तु इदानीं देशं स्मार्ट इंडिया इति उन्नत राष्ट्रत्वेन समापादयितुं चेष्टा प्रारब्धा। तदर्थम् आधारजातम् उपलब्धं वर्तते, केवलं परिणामाः प्रतीक्ष्यन्ते। अत्र प्रथमं कार्यमस्ति देशस्य 100 नगराणां स्मार्ट सिटी इति उन्नत नगरेषु आपादनम्। अस्यां योजनायां प्राबल्यं प्रदत्तं भारतस्य पूर्वोत्तर दिशि पूर्वस्यां च दिशि अवस्थितानां अनियोजितानां वसतीनां उन्नतेषु नियोजितेषु नगरेषु परिवर्तनाय। 100 नगराणाम् अस्यां सूचौ पश्चिम दिग्विभागे बीकानेर, सूरत सदृशानि, दक्षिण दिशि मदुरै, कोझिकोड प्रभृतीनि, उत्तरस्यां दिशि देहरादून, जम्मू सदृशानि, पूर्वस्यां च मुजफ्फरपुर, बेगूसराय प्रभृतीनि, ईशानीय दिग्विभागे च अगरतला, आइजॉल, दिसपुर, ईटानगर, इम्फाल, गंगटोक सदृशानि नगराणि समावेलयितुं विनिर्णीतम्। प्रश्नः अयम् उदेति यद् एषां नगराणाम् उन्नयनेन किं सेत्स्यति। वस्तुतः नगराणाम् एकं चरित्रम् उत वा स्वरूपं भवति, परञ्च
भारतीय नगराणां वर्तमानं स्वरूपम् अनियोजितानां जनाकीर्ण नगराणां चास्ति। एतानि नगराणि तादृशेषु नगरेषु परिवर्तयिष्यन्ते यत्र जनाः साइकिल इति द्विचक्रिका वाहनं चालयितुं प्रभवेयुः, मार्गेषु पदातिभ्यः अवकाशः स्यात्, उद्यानानि स्युः, वाहनानां गमनागमनं निर्बाधं भवेत्, मार्गाः भवनानि च नियोजित रीत्या निर्मितानि स्युः, विद्युत् जल अंतर्जाल प्रभृतीनां सामान्य सौविध्यानां निर्बाधम् आपूर्तिः स्यात्। प्रधानमन्त्री श्री मोदी समीहते यत् तादृशी उन्नतानि नगराणि स्युः यत्र अहर्निशं नागरिकेभ्यः आवश्यक सेवाः उपलब्धाः भवेयुः, जनाः प्रविधि मूलकाः सेवाः आप्नुयुः, सेवाश्च प्रविधि माध्यमेन निभालिताः स्युः। भारतम् उन्नतं राष्ट्रम् आपादयितुं गतिः आवश्यकी वर्तते। भारतीय रेल यानानां मन्दगत्या प्रचालनस्य छविं खण्डयितुं बुलेट ट्रेन इति अतितरां तीव्रगतिकानां रेल यानानां परिचालनस्य परियोजना प्रारब्धा। नातिचिरादेव मुम्बई नगरात् अहमदाबाद नगरं प्रति बुलेट ट्रेन परियोजना समारप्स्यते। भारतस्य प्राविधिक समुन्नतिः स्यात् उत वा रेल यानानां अद्भुता तीव्रगतिः, यद् विषये अस्माभिः सामान्य ज्ञानस्य ग्रन्थेषु पठ्यते स्म, भारतम् इदानीम् उन्नत राष्ट्राणां विशिष्टे गुल्मे अन्यतमं भवितुं सन्नद्धं वर्तते। चंद्रभूषण झा, संस्कृत वार्ताः, डीडी न्यूज, दिल्ली। सम्प्रति एका महत्वपूर्णा सूचना। डीडी न्यूज इत्यनेन सहायक संस्कृत संपादक, संस्कृत प्रवाचक, संस्कृत वार्ताहर पदेभ्यः आवेदनानि आमन्त्र्यन्ते। एतानि पूर्णतः अस्थायि पदानि विद्यन्ते। अधिकं विवरणं www.ddinews.gov.in इति अन्तर्जालस्थानकात् अधिगन्तुं शक्यते। अस्य मासस्य 29 दिनाङ्कः आवेदनार्थम् अन्तिमो दिवसः अस्ति। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।